तृतीय स्कंदः अतः प्रथमोऽध्यायः फ्रॉम श्लोक 1 श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवमेतत् मैत्रेयो भगवान् किल एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहवृद्धिमत् तत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृत्तिमते तत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृत्तिमते श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल शत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृत्तिमते यद्वायं मन्त्रकृद्मो भगवान् अखिलेश्वरः कौरवेन्द्रगृहं विद्वा प्रविवेशात्मसात्कृतम् राज उवाच राजोवाच राजोवाच कुत्र क्षत्रुर्भगवता मैत्रेयेनास सङ्गमः पुत्र क्षत्रुर्भगवदा मैत्रेयेनास संगमः पुत्र भगवदा मैत्रेयेनास संगमः कदा वा सह संवाद एतद्वर्णयनः प्रभो तदा वा सग संवाद एतत्पर्णयनः प्रभो कथा वा सग संवाद एतत्पर्णयनः प्रभो राजोवाच कुत्र क्षत्रुर्भगवदा मैत्रेयेनास संगमः कदा वा सग संवाद एतत्पर्णयनः प्रभो एतद्वर्णयनः प्रभो एतत्वर्णयनः प्रभो एतत्वर्णयनः प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसी प्रश्नः साधुवानोपबृंहितः सूत उवाच सूत उवाच सूत उवाच स एवं ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता स एवं ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता य एवं ऋषिर्वर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति प्रत्यागतं प्रत्यागतं सुबुहुवित् सुबहुवित् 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 प्रीतात्मा सूयतामिति प्रत्यागतं सुबहुवित् प्रीतात्मा सूयतामिति सूत उवाच य एवं स ऋषिर्वर्योऽयं एवं य एवं स स ऋषिर्वर्य
स एवं ऋषिर्वर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्यागतं सुबहुवित् प्रीतात्मा सूयतामिति। श्रीशुक उवाच यदा तु राजा स्वसुतान साधु पुष्टन्न धर्मेण विनष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेक्ष्य लाक्षा भवने ददाह यदा सभायां कुरु देवदेव्याः यदा सभायां कुरु देवदेव्याः यदा सभायां कुरु देवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यम् केशाभिमर्शं सुधकर्मगर्ग्यम् केशाभिमर्शं सुधकर्मगर्ग्यम् न वारयामास नृपस्नुषायाः न वारयामास नृपस्नुषायाः न वारयामास नृपस्नुषायाः स्वास्त्रैर्हरन्त्या कुचकुङ्कुमानि स्वाश्रैर्हरत्या कुचकुङ्कुमानि स्वाश्रैर्हरन्त्याः कुचकुङ्कुमानि यथा सभायां कुरु देवदेव्याः केशाभिमर्शं सुधकर्मगर्क्यम् न वारयामास नृपस्नुषायाः स्वाश्रैर्हरन्त्या कुचकुङ्कुमानि। द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचदोदात् समयेन दायम् तमोजुषाणो यदजातशत्रोः यदा च पार्थः प्रहितः सभायाम् यदा च पार्थः प्रगितः सभायाम् यदा च पार्थः प्रगितः सभायाम् जगद्गुरुर्यानि जगाद कृष्णः जगद्गुरुर्यानि जगाद कृष्णः जगद्गुरुर्यानि जगात् कृष्णः न तानि पुंसाम् अमृतायनानि न तानि पुंसाम् अमृतायनानि न तानि पुंसाम् अमृतायनानि राजोरुमेणे क्षतपुण्यलेशः राजोरुमेने शतपुण्यलेशः राजोरुमेने शतपुण्यलेशः यथा च पार्थ प्रगितः सभायां जगद्गुरुर्जानि जगाद कृष्णः
न तानि पुंसाममृतायनानि राजोरुवेनेशदपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अताः तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायम् अजातशत्रो प्रतियच्छदायम् अजातशत्रो प्रतियच्छदायम् तितिक्षतो दुर्विषहं तवागः तिदिक्षदो दुर्विषहं तवागः तिदिक्षदो दुर्विषहं तवागः सहानुजो यत्र वृकोदराहिः तदानुजो यत्र वृकोदराहिः सहानुजो यत्र वृकोदराहिः श्वसनृषा यत्त्वमलं बिभेषि स्वसनृषायन् त्वमलं बिभेषि स्वसनृषाय त्वमलं बिभेषि अजातशत्रो प्रतियश्चदायो तिदिक्षदो दुर्विषहं तवागः सगानुजो यत्र वृकोदरागिः स्वसनृषाय त्वमलं बिभेषि पार्तांस्तु देवो भगवान् मुकुन्दः गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवः विनिर्जिताशेष नृदेवदेवः सदोष पुरुषद्विडास्ते स एष दोषः पुरुषत्विडास्ते स एष दोषः पुरुषत्विडास्ते गृहान् प्रविष्टो यमपत्यमत्या गृगान् प्रविष्टो यमपत्यमत्या गृगान् प्रविष्टो यमपत्यमत्या पुष्णासि कृष्णादिमुखो गतश्रीः पुष्णानि कृष्णात् विमुखो गतश्रीः पुष्णासि कृष्णात् विमुखो गतश्रीः त्यजाश्वशैवं कुलकौशलाय यजाश्वशैवं कुशकौशलाय त्यजाश्वशैवं यजाश्वशैवं कुशकौशलाय यजाश्वशैवं कुशकौशलाय त्यजाश्वशैवं कुलकौशलाय
यजास्व शैवं कुशकौशलाय करेक्टा यजास्व त्यजाश्वशैवम् त्यजाश्व आमाम् त्यजाश्व शैवं कुशकौशलाय त्यजाश्व शैवं कुशकौशलाय स ये कुलकौशलाय कुल कुलकौशलाय कुलकौशलाय स एष दोषः पुरुषत्पीडास्ते मृगान् प्रविष्टो यमपत्यमथ्या पुष्णासि कृष्णात् विमुखो गदश्रीः तजास्व शैवौ कुलकौशलाय इत्योचिवान् तत्र सुयोधनेन इत्यादिवां तत्र सुयोधनेन इत्यादिवां तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण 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 असत्कृतः सत्स्पृहणीयशीलः असत्कृतस्तत्ग्रहणीयशीलः असत्कृतस्तत्ग्रहणीयशीलः क्षत्ता सकर्णानुजसौबलेन सत्तासकर्णानुजसौबलेन सत्तासकर्णानुजसौबलेन इत्युच्चिवां तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतस्तत्ग्रहणीयशीलः सत्तासकर्णानुजसौबलेन स येन मत्रोपजुहाव जिह्मम् स येन स मत्रोपजुगाव येन क स येन मत्रोपजुहाव जिह्मम् जिह्वम् कयेन मत्रोपजुगाव जिह्मम् जिह्मं स दास्या एकमत्रोपजुगाव जिह्मम् दास्यासुतं तद्बलिनैव पुष्टः दास्यासुतं यत्पलिनैव पुष्टः दास्यासुतं यत्पलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते तस्मिन् प्रदीपः परकृत्य आस्ते तस्मिन् प्रदीपः परकृत्य आस्ते निर्वास्यतामाशु पुराच्छ्वसानः निर्वास्य दामाशु पुरच्छ्वसानः पुराच्छ्वसानः पुराच्छ्वसानः निर्वास्य दामाशु पुराच्छ्वसानः कयेन मत्रोपजुगाव जिह्मौ दास्यासुतं यद्बलिनैव पुष्टः तस्मिन् प्रदीपः परकृत्य आस्ते निर्वास्य दामास्तु पुराच्छ्वसानः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा प्रेमिकेत सद्गुरु महाराज की जय भीष्म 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 पितामह महाराज की जय जय